तन्नस्तुरीपमद्भुतं पुरुक्षुत्वष्टा सुवीरम् राजस्पोषं विश्यतु नाभिमस्मे वनस्पते वसृजाररानस्त्वना देवेषु अग्निर्हव्यकोशपिता सूतजाति अग्ने स्वाहा गृणहि जातवेद इन्द्राय हव्यम् विश्वे देवा हविरिदन्दुषन्ताम् हिरण्यगर्भः समवर्तदाग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीन्द्यामुदे माङ्गस्मै देवाय हविषा विधेमा यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदश्च दुष्पदः कस्मै देवाय हविषा विधेमा य आत्मदा बलदा यस्य विश्व उपासते प्रसिषय्यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेमा यस्येमे हिमवन्दो महित्वा यस्य समुद्रगूरसजा सहाहुः यस्येमाः प्रदिशो यस्य बाहू कस्मै देवाय हविषा विधेमा यङ्ग्रन्दसि अवसातस्तभाने अभ्यैक्षेतां मनसा रेजमाने यत्राधिसूर उदितौ येति कस्मै देवाय हविषा विधेमा येन द्यौरुग्रा पृथिवी च दृढे येन सुवस्तभितं येन नाकः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेमा आपो हयन्महतीर्विश्वमाजं दक्षन्दधाना जनयन्तीरग्निम् ततो देवानां निरवर्ततासुरेकः कस्मै देवाय हविषा विधेमा यश्चिदापो महिना पर्यपश्यद्दक्षन्दधाना जनयन्तीरग्निम् यो देवेष्वधिदेव एक आसीत् कस्मै देवाय हविषा विधेमा ॐ शान्तिः शान्तिः शान्तिः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। प्रय आरुष्यति पृष्टस्य थासेरा मातरा विविशुः सप्तवाणीः परीक्षिता पितरा सञ्चरेते प्रसरस्राते दीर्घमायः प्रयक्षे विवक्षसोऽथेन वो वृष्णो अश्वादेवीर्वहन्ते ऋतस्य त्वा सतसि क्षेमयन्तं पर्येकाचरति वर्तलिङ्गौः आसेमरोहत्सु यमा भवन्तीः पतिश्चिकित्वान्तयविद्रयीणाम् प्रणीलपृष्ठो अददस्ति